स्मृतापि तरुणातपं करुणया हरन्ती नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। वाग्देवते करुणयात्र दिश प्रसादं संदर्शयात्मविभवं रसनांगणे मे तुष्टा भवन्तु विबुधाः सुजनाः समस्ताः नृत्यन्तु सर्वविध सुंदर शब्दसार्थाः। अयि भोः सरस साहिती समुपासन आसक्ताः हृद्यानवद्य गद्य पद्य विरचना निपुणाः विद्वद्गणाः अहमधुना पंडितराजस्य जगन्नाथस्य विषये कांश्चन विषयान् भवतां समक्षं समुपस्थापयितुम् इच्छामि। संस्कृत साहित्ये आदिमाः वेदाः तत्रैव सुन्दरं साहित्यमस्ति, तथैव साहित्य विमर्शोऽपि उपलभ्यते। ऋषिभिः एतत् सर्वं साक्षात्कृतम्। उत त्वः पश्यन् न ददर्श वाचम् उत त्वः शृण्वन् न शृणोत्येनाम् अथो उत अन्यस्मै सा स्वयं प्रादर्शयत् इति वयं शृण्मः। पश्यन्नपि कश्चित् वाचं न पश्यति, शृण्वन्नपि न शृणोति। कस्मैचित् वाक् स्वरहस्यं विवृणोति। अतः तादृशः काव्यविमर्शः पूर्वस्मिन् काले एव जातः। तत्र अत्रासखायः सख्यानि जानते भद्रैषां लक्ष्मीर्निहिताधिवाची इति प्रोक्तम्। येषां वाचि शब्दार्थयोः सख्यं भवति तत्र लक्ष्मीः निहिता भवति इति प्राचीनाः ऋषयः स्पष्टम् अब्रुवन्। तादृश साहित्यस्य विमर्शे जायमाने बहवः विपश्चिदपश्चिमाः तद्विषये स्वाभिप्रायान् प्रकटीचक्रुः। भामहः, उद्भटः, रुद्रटः, अभिनवगुप्तः, मम्मटः एवं बहवः काव्यविमर्शकाः काव्यमीमांसकाः स्वाभिप्रायान् प्राकाशयन्। तत्र एकस्य युगस्य अन्तिमे भागे दृश्यते महान् विद्वान् जगन्नाथ नामा। जगन्नाथ पंडितः
पंडितराज इति ख्यातः। तस्य विषये अधिकं न ज्ञायते, तथापि सः तैलङ्गः ब्राह्मणः, वेङ्गिनाडु विभागे सः अवर्तत। पञ्चदशभ्यः वर्षेभ्यः पूर्वम् अहम् आन्ध्रप्रदेशस्य एकं ग्रामं गतवान्। तत्र मुङ्गण्ड इति इदानीं तस्य ग्रामस्य नाम वर्तते, किन्तु तस्य मूलनाम मुनिखण्ड इति। तादृश मुनिखण्ड ग्रामे जगन्नाथः सञ्जातः इति श्रूयते। तद्वंशजाः इदानीमपि वर्तन्ते। तस्मिन् मुङ्गण्डग्रामे 15 वर्षेभ्यः पूर्वं जगन्नाथोत्सवः आचरितः। तत्र रसिकान् उद्दिश्य भाषितुम् अहम् आहूतः। तदानीं जगन्नाथस्य जन्म ग्रामम् अहम् अद्राक्षम्। एवं वर्तते, तादृश तैलङ्गदेशे सञ्जातः अयं जगन्नाथः स्वपितुः सकाशादेव नानाविद्याः जग्राह। तस्य पिता पेरुभट्टः, तस्य माता च लक्ष्मीः इति ज्ञायते। रसगंगाधराख्ये महति ग्रन्थे अयं जगन्नाथः स्वविषयान् कांश्चन व्यनक्ति। स्वपितुः विषये सः वदति, श्रीमज्ञानेन्द्रभिक्षोरधिगत सकल ब्रह्मविद्या प्रपञ्चः काणादी राक्षपादीरपि गहनगिरो यो महेन्द्रादवेदीत्। देवादेव अध्यगीष्ट स्मरहर नगरे शासनं जैमिनीयम् शेषांक प्राप्त शेषामल भणितिरभूत् सर्वविद्याधरो यः इति। जगन्नाथस्य पिता पेरुभट्टः ज्ञानेन्द्र भिक्षोः वेदान्तम् अधीतवान्, ब्रह्मविद्याम् अधीतवान्। काणादीः आक्षपादीरपि गहनगिरः वैशेषिकं शास्त्रं न्यायशास्त्रञ्च महेन्द्राख्यात् गुरोः अधीतवान्। तदनन्तरं देवादेव खण्डदेव इति मीमांसकः प्रसिद्धो वर्तते। तस्मात् खण्डदेवात् मीमांसां पूर्वमीमांसाम् अध्यगीष्ट। शेषांक प्राप्त शेषामल भणितिरभूत्। शेषवीरेश्वरः इति महान् वैयाकरण आसीत्। तस्मात् शेषभणितीः पतञ्जलेः सर्वाणि वचनानि महाभाष्यरूपाणि सः अधीतवान्। एवं सर्वविद्याधरः यः अभूत्, तादृशस्य पेरुभट्टस्य सुतः अयं जगन्नाथः। पाषाणादपि पीयूषं स्यन्दते यस्य लीलया तं वन्दे पेरुभट्टाख्यं लक्ष्मीकान्तं महागुरुम् इति सः वदति।
ಏವಂಚ ಪೇರುಭಟ್ಟಃ ಮಹಾನ್ ಗುರುಃ ಸ್ವಪುತ್ರಂ ಜಗನ್ನಾಥಂ ಸರ್ವಾಸು ವಿದ್ಯಾಸು ಅಧ್ಯಾಪಿತವಾನ್ ಇತಿ ಜ್ಞಾಯತೆ. ಏವಂ ಪ್ರಾಪ್ತ ಸಕಲ ವಿದ್ಯಃ ಅಯಂ ಜಗನ್ನಾಥಃ ನಿತಾಂತಂ ಪ್ರಸಿದ್ಧಃ तेलंगाणादेशात् आंध्रप्रदेशात् सः वाराणसीं गतवान्. वाराणस्यां नाना विदुषः दृष्ट्वा तैः सह संवादान् कृत्वा सर्वासु विद्यासु स्वीयं पाण्डित्यं प्रदर्शयामास. तस्य सहजा प्रतिभा आसीत्. अतीव श्रेष्ठं साहित्यं स्रष्टुं तस्य शक्तिः दैवदत्ता अवर्तत. तादृश्याः शक्तेः प्रभावात् समस्तेऽपि भूमण्डले सः प्रसिद्धो बभूव. तस्य प्रसिद्धिः एतावती जाता यत् तदानीं दिल्ल्यां यः यवनाधिपः आसीत् शाह जहान इति चक्रवर्ती मोघल चक्रवर्ती यः आसीत् तेनापि चक्रवर्तिना जगन्नाथस्य कविता चातुर्यं श्रुतम्. अतः अयं जगन्नाथः दिल्लीश्वरस्य आस्थानं जगाम. तत्र च आश्रयं प्राप. अतएव तेन कथितम् इति वदन्ति दिल्लीश्वरो वा जगदीश्वरो वा मनोरथान् पूरयितुं समर्थः अन्येन केनापि नृपेण दत्तं शाकाय वा स्यात् लवणाय वा स्यात् इति. एवञ्च स्वयं सः वदति दिल्लीवल्लभ पाणिपल्लवतले नीतं नवीनं वयः इति. तस्मात् दिल्लीवल्लभस्य पाणिपल्लवतले एव यौवनम् अयं जगन्नाथः निनाय. एतादृशकाले तस्य जगन्नाथस्य कस्याञ्चित् यवन्यां प्रेम अंकुरितः इति वदन्ति. तस्य प्रेम्णः प्रभावात् अयं जगन्नाथः तस्याः विषये कानिचन पद्यानि विरचितवान् इति वदन्ति. यवनी नवनीत कोमलांगी शयनीये यदि लभ्यते कदाचित् अवनीतलमेव साधु मन्ये नवनी माघवनी विनोदहेतुः इयं सुस्तनी मस्तकन्यस्तकुम्भा कुसुम्भारुणं चारु चेलं वसाना समस्तस्य लोकस्य चेतप्रवृत्तिं गृहीत्वा घटेन्यस्य यातीव भाति इत्यादीनि सुन्दराणि पद्यानि तस्याः यवन्याः विषये जगन्नाथेन रचितानि इति वदन्ति. अयं विषयः सत्यो वा मिथ्या वा वयं न जानीमहे. तथापि लोके प्रसिद्धिस्तु वर्तते. अयं जगन्नाथः एवं नाना विद्याः प्राप्य मोघल चक्रवर्तिनः शाहजहानस्य दाराशिको इति प्रसिद्धस्य पुत्रस्य सख्यं प्राप्तवान्. अयं चक्रवर्ती कुमारः विद्या
आसक्तः प्रेमी आसीत्, नाना भाषाः सः अधीतवांश्च इति वदन्ति। तेन उपनिषदः पर्शिया भाषायाम् अनूदिताः इत्यपि प्रथा वर्तते। किन्तु तस्य मोघलचक्रवर्तिनः शाहजहानस्य 4 पुत्राः आसन्। यद्यपि अयं दाराशिको प्रथमः पुत्रः, ज्येष्ठः पुत्रः, अतः कारणात् स एव उत्तरत्र चक्रवर्ती भविष्यति इति जनानां निरीक्षा आसीत्। एतत् सर्वं क्रिस्तशक 7th शतमाने, 17 शतमाने अभूत् इति वदन्ति। तत्र दुर्दैवात् कनिष्ठपुत्रः औरङ्गजेबः स्वपितरं कारागृहे निवेश्य ज्येष्ठभ्रातॄन् 3 निहत्य स्वयमेव चक्रवर्ती बभूव इति वदन्ति। अनेन कारणेन जगन्नाथस्य निराश्रयत्वं जातम्। औरङ्गजेबः संस्कृतसाहित्ये वा भारतधर्मे वा अनासक्तः। अतः कारणात् अयं जगन्नाथः निराश्रयो भूत्वा अन्यत्र बभ्राम। सः स्वावस्थां कथयति। पुरा सरसि मानसे सरससारसालिस्खलत् सुरभीकृते पयसि यस्य यातं वयः सपल्वल जलेधुना मिलदनेक भेकाकुले मरालकुलनायकः कथय रे कथं वर्तताम् इति। एवञ्च यदा शाहजहानस्य प्रभुत्वमासीत् तदानीं मानसे सरोवरे हंस इव अयं जगन्नाथः चिक्रीड। किन्तु तदनन्तरम् अनेकेषु स्थलेषु कष्टमयेषु तेन कालः नीतः। स पल्वलजले अधुना मिलदनेक भेकाकुले मरालकुलनायकः अयं कलहंसः कथय रे कथं वर्तताम् इति पृच्छति। जानन्तु भवन्तः तस्य दुःखं, तस्य कष्टम्। एवं देशेषु भ्रमणं कुर्वन् सः कामरूपदेशं गतः। इदानीम् अस्साम् इति कथ्यते सः देशः। तत्र प्राणनारायणः इति राजा आसीत्। तस्य प्राणनारायणस्य आश्रये कञ्चित् कालम् उवास। तदनन्तरं सः पश्चिमां दिशं गत्वा जयपुरे उवास इति वदन्ति। एवं तस्य आयुः नीतं। कदाचित् सन्तोषेण, कदाचित् वैभवेन, कदाचित् दुःखेन, कदाचित् श्लोकेन, कदाचित् शोकेन, अनेकाभिः रीतिभिः सः स्वकालं निनाय। अयं साहित्यविषये तन्मर्माणि ज्ञात्वा
ಅತೀವ ಸುಂದರಾಣಿ ಪದ್ಯಾನಿ ಕಾನಿಚನ ಗದ್ಯಾನಿ ಚ ರಚಯಾಮಾಸ ಇತಿ ಜ್ಞಾಯತೆ. ಇದಾನೀಂ ಸರ್ವಂ ನೋಪಲಭ್ಯತೆ. ಕಾಲಸ್ಯ ಮಹಿಮ್ನಾ ಬಹು ಕವಲಿತಂ ನಷ್ಟಂ ತತ್. ತಥಾಪಿ ಯಲ್ಲಭ್ಯತೆ ತದೇವ ಅತೀವ ಸುಂದರಂ ತದೇವ ಆಕರ್ಷಕಂ. ಸಮಗ್ರೇಪಿ ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯೆ ಮಧುರತಮಂ ಆಹ್ಲಾದಕತಮಂ ಕ್ವ ಲಭ್ಯತೆ ಇತಿ ಚೇತ್ ಜಗನ್ನಾಥಸ್ಯ ಗ್ರಂಥೇಷು. ಕಾಳಿದಾಸಮಪಿ ಅತಿಶೇತೆ ಅಯಂ ಜಗನ್ನಾಥಃ ಕವಿತಾ ಮಾಧುರ್ಯೇ. ಕಿಂ ಬ್ರೂಮಃ ಮಾಧುರ್ಯ ಭಾರ ಭಂಗುರ ಸುಂದರ ಪದವರ್ಣ ವಿನ್ಯಾಸಾಂ ಇತಿ ವದತಿ. ತಾದೃಶೀಮೇವ ವಾಚಂ ಸಹ ಸರ್ವದಾ ವದತಿ ಸ್ಮ, ಸರ್ವದಾ ರಚಯತಿ ಸ್ಮ. ತತ್ರ ತಸ್ಯ ಮುಖ್ಯಃ ಗ್ರಂಥಃ ರಸಗಂಗಾಧರಃ ಇತಿ ಕಥ್ಯತೆ. ಅನ್ಯಾನಿ ಕಾನಿಚನ ಗಂಗಾಲಹರಿ, ಯಮುನಾಲಹರಿ, ಆಸಫವಿಲಾಸಃ, ಚಿತ್ರಮೀಮಾಂಸಾ ಖಂಡನಂ ಇತಿ ಕೇಚನ ಗ್ರಂಥಾಃ ಉಪಲಭ್ಯಂತೆ. ಆಸಫವಿಲಾಸಃ ನೋಪಲಭ್ಯತೆ. ತಸ್ಯ ಪದ್ಯದ್ವಯಂ ಅತ್ರ ರಸಗಂಗಾಧರೆ ಏವ ನಿವೇಶಿತಂ ಉಪಲಭ್ಯತೆ. ಸರ್ವತ್ರಾಪಿ ಸಹ ಶ್ರೀಕೃಷ್ಣಸ್ಯ ಪರಮಭಕ್ತಃ ಇತಿ ಜಾನೀಮಃ. ಕರುಣಾಲಹರಿ ಇತಿ ಯಃ ಗ್ರಂಥಃ ತೇನ ಪ್ರಾಣೀಯತ ತತ್ರ ಶ್ರೀಕೃಷ್ಣಸ್ಯ ವಿಷಯೇ ತಸ್ಯ ಭಕ್ತಿಃ ಕೀದೃಶಿ ಇತಿ ಜ್ಞಾಯತೆ. ಏಕಂ ಪದ್ಯಂ ಉದಾಹರಾಮಿ. ಮೃದ್ವೀಕಾರಸಿತಾ ಸಿತಾ ಸಮಶಿತಾ ಸ್ಫೀತಂ ನಿಪೀತಂ ಪಯಃ ಸ್ವರ್ಯಾತೇನ ಸುಧಾಪ್ಯಧಾಯಿ ಕತಿಧಾ ರಂಭಾಧರ ಖಂಡಿತಃ. ಸತ್ಯಂ ಬ್ರೂಹಿ ಮದೀಯ ಜೀವ ಭವತಾ ಭೂಯೋ ಭವೆ ಭ್ರಾಮ್ಯತಾ ಕೃಷ್ಣೇತ್ಯಕ್ಷರಯೋಃ ಅಯಂ ಮಧುರಿಮೋದ್ಗಾರಃ ಕ್ವಚಿಲ್ಲಕ್ಷಿತಃ. ಲೋಕೆ ಸರ್ವೇ ಯತ್ ಖಾದಿತುಮಿಚ್ಛಂತಿ ಸಾ ಮೃದ್ವೀಕಾ ರಸಿತಾ. ಸಿತ ಶರ್ಕರ, ಸಮಶಿತ ಭಕ್ಷಿತ. ಸ್ಫೀತಂ ಪಯಃ ಗೋದುಗ್ಧಂ ಪೀತಂ. ಸ್ವರ್ಗಂಗತೇನ ಕಸ್ಮಿಂಶ್ಚಿದಪಿ ಜನ್ಮನಿ. ಸ್ವರ್ಗಂಗತೇನ ಹೇ ಜೀವ ತ್ವಯಾ ರಂಭಾಧರಃ ಅಪಿ ಖಂಡಿತಃ. ತತ್ವಂ ಬ್ರೂಹಿ ಮದೀಯ ಜೀವ ಭವತಾ ಭೂಯೋ ಭೂಯೋ ಇತ್ಯಸ್ಯ ಪುನಃ ಪುನಃ ಮುಹುರ್ಮುಹುಃ ಅಸ್ಮಿನ್ ಲೋಕೆ ಭ್ರಾಮ್ಯತಾ ಕೃಷ್ಣ ಇತ್ಯಕ್ಷರಯೋಃ ಅಯಂ ಮಧುರಿಮೋದ್ಗಾರಃ ಮಧುರಿಮ್ನಃ ಉದ್ಗಾರಃ ಕ್ವಚಿತ್ ಲಕ್ಷಿತಃ ಕಿಂ ಇತಿ ಜೀವಂ ಪ್ರತಿ ಜಗನ್ನಾಥಃ ಪೃಚ್ಛತಿ. ಏತೇನ ಶ್ರೀಕೃಷ್ಣಸ್ಯ ವಿಷಯೇ ತಸ್ಯ ಭಕ್ತಿಃ ಗಂಭೀರಾ ಕೀದೃಶಿ ಇತಿ ಜ್ಞಾಯತೆ. ತತಃ ತಸ್ಯ ಗಂಗಾಯಾಂ ಅತೀವ ಭಕ್ತಿಃ ಅತಯೇವ ಗಂಗಾಲಹರಿ ತೇನ ವಿರಚಿತಾ. ಕೈಶ್ಚಿತ್ ಕಥಾ ಕಥ್ಯತೆ. ಸಹ
गंगायाः तीरे सुष्वाप गंगालहर्याः एकम् एकं पद्यं रचयित्वा सः भणति स्म। यदा यदा एकं पद्यं तेन उच्चारितं तदा एकैकं सोपानम् आक्रम्य गंगा आगता। 50 श्लोकानां समाप्तौ गंगायाः प्रवाहः जगन्नाथं निनाय इति। केवलं कथा एषा, वस्तुतः तथा नाभूत्। कथं जानीमः इति चेत् रसगंगाधरे एव गंगालहर्याः पद्यमुदाह्रियते। अतः तेन रचितं, जनैस्तु एवं कथा कथ्यते इति ज्ञातव्यम्। तत्र रसगंगाधरः यद्यपि अपूर्णः, उत्तरालंकारस्य श्लोक एकः अर्धे एव परित्यक्तः। कथमेवमभूत्? अस्माकं सर्वेषामपि संस्कृताभिमानिनां दुर्दैवस्य अतीव दुःखस्य कारणमिदं यत् रसगंगाधरः पूर्णः न उपलभ्यते। प्रायः जगन्नाथस्य आयुः मध्ये एव समाप्तं स्यात्। अतः अयं ग्रन्थः अपूर्ण एव अवशिष्टः। तथापि यावदुपलभ्यते तावता वयं बहून् विषयान् ज्ञातुम् अवगन्तुं समर्थाः भवामः। तत्र अस्मिन् ग्रन्थे रसगंगाधर नाम्नि कीदृशः विमर्शः तेन प्रस्तूयते इति यदा ग्रन्थम् अधीयामहे तदा आश्चर्यान्विताः वयं भवामः। एकैकस्मिन्नपि विषये तस्य निशिता धीः कथम् अन्तः प्रविश्य एतादृशान् विषयान् प्रतिपादयति इति अद्भुतमिदम्। यद्यपि श्रेष्ठाः विमर्शकाः पूर्वं बभूवुः, आनन्दवर्धनः, अभिनवगुप्तः, मम्मटः, महिमभट्टः, रुय्यकः, विश्वनाथः, अप्पय्यदीक्षितः इति बहवः बभूवुः। स्वेषु स्वेषु प्रबन्धेषु तैः अतीव सूक्ष्माः विचाराः प्रकटिताः। तथापि यदा रसगंगाधरं पठामः तदा अन्यत् सर्वमपि कान्तिहीनमिव भाति। सूर्यस्य पुरस्तात् दीपाः इव अन्ये भान्ति। तत्र किं कारणमिति चेत् जगन्नाथस्य प्रकृतिजन्या नैसर्गिकी प्रतिभा। लोके वयं किं पश्यामः? कालिदासादयः कवयः भवन्ति, किन्तु तैः काव्यमीमांसा न कृता। मम्मटादयः केचन काव्यमीमांसकाः भवन्ति, किन्तु तेषां काव्यशक्तिः तादृशी नासीत्। जगन्नाथस्य तु उभयमपि, तस्य कविताशक्तिरपि अद्वितीया, विमर्शनशक्तिरपि अद्वितीया। न ह्येकस्मिन् अतिशयवतां
सन्निपातो गुणानां एकः सूते कनकमुपलः तत्परीक्षाक्षमोऽन्यः कश्चिद्वाचो रचयितुमलं मर्ष्टुमेवापरस्तां कल्याणीते मतिरुभयथा विस्मयं नस्तनोति। पश्यन्तु कथम् अनयोर्द्वयोश्शक्त्योः गङ्गायमुनयोरिव संगमः अस्मिन् दृश्यते इति। एकस्मिन् वस्तुनि बहूनां गुणानां समवायः न भवति, न ह्येकस्मिन् अतिशयवतां सन्निपातो गुणानां। तत्र उदाहरणं ददाति प्राचीनः कोऽपि कविः, एकः सूते कनकम् उपलः, कश्चन अश्मा सुवर्णम् उत्पादयति, तस्मिन् अश्मनि सुवर्णम् उपलभ्यते, किन्तु अन्यः कोऽपि भवति उपलः येन सुवर्णस्य शुद्धिः परीक्ष्यते। एतद्द्वयमपि एकस्मिन् उपले एकस्मिन् अश्मनि न दृश्यते। एवं कश्चिद् वाचो रचयितुमलं, वचसां रचनायां कस्यचन चातुर्यं विमर्ष्टुम् अन्यः अपेक्षते, किन्तु जगन्नाथस्य अयं विशेषः यत् सः रसवतीः वाचः स्रष्टुमपि शक्नोति, ताः मर्ष्टुमपि शक्नोति, विस्मयं न स्तनोति इति वदन्ति। तादृश एव अयं जगन्नाथः। उभये शक्ति अस्मिन् स्तः इति तदानीन्तनानाम् एव विदुषाम् आश्चर्यमभूत्, किमस्माकं साधारणानाम्। अयं जगन्नाथः केनापि कारणेन, वयं कारणं न जानीमः, पूर्वतनस्य अप्पय्यदीक्षितस्य विषये कटाक्षं सर्वदा क्षिपति। अप्पय्यदीक्षितेन चित्रमीमांसा कुवलयानन्दः इति ग्रन्थद्वयं व्यरचि। तयोर्ग्रन्थयोः नितान्तं खण्डनं क्रियते जगन्नाथेन। क्वचित् तस्य खण्डना तेन कृता टीका अस्मान् विस्मापयति, क्वचित् तु केवलम् आग्रहेण दूषयति इत्यपि प्रतिभाति। सूक्ष्मं विभव्यमयका समुदीरितानाम् अप्पय्यदीक्षितकृतौ इह दूषणानां यदि कश्चित् समुद्धरणं विदध्यात् तस्याः मुज्ज्वलमतेः चरणौ वहामि इति वदति। जगन्नाथः स्वयं चित्रमीमांसा खण्डनाख्यस्य ग्रन्थस्य आदिमे भागे। प्रायः जगन्नाथः अप्पय्यदीक्षितं न ददर्श, तयोः काल एव भिन्नः। तथापि केन कारणेन एतादृशं वैरस्यं जातम् इति वयं न जानीमः। चित्रमीमांसायाः खण्डनं रसगंगाधरे एव स्थले स्थले दृश्यते। तादृशखण्डनवाक्यानि एव एकत्र समावेश्य चित्रमीमांसा खण्डनं विरचितम्। अयं न पृथक् ग्रन्थः। चित्रमीमांसा खण्डने ये ये विषयाः कथिताः प्रायः ते सर्वेपि रसगंगाधरे एव उपलभ्यन्ते। तर्हि रसगंगाधरस्य वैशिष्ट्यं किम्?
अस्मिन् ग्रन्थे के विषयाः प्रतिपादिताः इति चेत् आदौ तावत् काव्यस्य लक्षणम् रमणीयार्थप्रतिपादकः शब्दः काव्यम् इति तेन लक्षणं व्यधायि। अन्यैः प्राचीनैः शब्दार्थयुगलं काव्यम् इति आग्रहः कृतः। तददोषौ शब्दार्थौ सगुणावनलङ्कृती पुनः क्वापि इति ममटभट्टेन कथितम्। किन्तु शब्दार्थयुगले काव्यत्वं नास्ति, शब्दे एव अस्ति इति जगन्नाथेन प्रत्यपादि। काव्यत्वं व्यासज्यवृत्ति भवितुं नार्हति। यदि व्यासज्यवृत्ति स्यात् काव्यत्वं तर्हि एकस्मिन्नेव काव्ये काव्यद्वयम् इति प्रतीतिः स्यात् प्रामाणिकानां, तथा न भवति। उभयपर्याप्तं धर्मं वयं ब्रूमः इति चेत् काव्यं श्रुतम् अर्थो न ज्ञातः इति प्रामाणिकव्यवहारस्य अयुक्तत्वं स्यात्। अतः कारणात् शब्दः एव काव्यम् इति आदौ सः प्रतिपादयति। अतीव सूक्ष्मेक्षिकया अयं विचारान् करोति। काव्यस्य कारणं केवला प्रतिभा इति च जगन्नाथस्य प्रतिपादनं। प्राचीनैः शक्तिर्निपुणता लोकशास्त्रकाव्याद्यवेक्षणात् काव्यज्ञ शिक्षयाभ्यासः इति हेतुस्तदुद्भवे इति त्रयं समुदितं हेतुः न तु हेतवः इति उक्तम्। किन्तु प्रतिभा एकैव काव्यस्य कारणं। सा प्रतिभा जन्मांतर संस्कारात् जायते, शिक्षया जायते, देवप्रसादात् गुरुप्रसादात् वा जायते इति जगन्नाथस्य अभिप्रायः। एतादृशं प्रतिभा विचारं सः प्रतिपाद्य स्वप्रतिभायाः निदर्शनं करोति। ततः काव्यञ्च उत्तमोत्तमम्, उत्तमं, मध्यमम्, अधमम् इति चतुर्धा भवति इति वदति। पूर्वैस्तु त्रैविध्यमेव प्रतिपादितम्, अनेन चातुर्विध्यं दर्शितम्। सर्वत्रापि कारणानि ददाति, निष्कारणं किमपि न वदति पंडितराजः। अन्यथा कथं वा मोघलचक्रवर्ती अस्मै पंडितराज इति उन्नतं बिरुदं प्रदद्यात्। अतः एवं पंडितराज पदवीं प्राप्य लोके शोभमानेन अनेन रसगंगाधरः व्यरचि। तत्रापि ग्रन्थनाम्नि एव रसशब्दनिवेशेन रसस्यैव काव्ये प्रामुख्यं, नीरसं वाक्यं कदापि काव्यं न भवति इति तेन सूच्यते। अतः एतादृशस्य काव्यात्मनः रसस्य प्रतिपादने अतीव वैचक्षण्यं प्रदर्शयति जगन्नाथः। सः भागः वस्तुतः पठनीयः। तत्र अस्य जगन्नाथस्य न्यायशास्त्रे यत् पाण्डित्यमासीत् तत्सर्वं गोचरीभवति। अन्येषु ग्रन्थेषु अलङ्कारग्रन्थेषु एतादृशं पाण्डित्यं, एतादृशी वैपश्चिति न गोचरीभवति। जगन्नाथस्य काव्ये एव
तथा दृश्यते। सर्वेषु विषयेषु तस्य प्रतिपादनशैली, तस्य सूक्ष्मेक्षिका अस्मान् विस्मापयति। पश्यन्तु, श्रीहर्षस्य नैषधं विद्वदौषधम् इति कथ्यते, किन्तु तादृशनैषधकाव्यस्य पद्यम् एकं स्वीकृत्य जगन्नाथः विमर्शं करोति। उपासनामित्यपि तु स्मरज्यते दिने दिने सावसरेषु बन्दिनां पठत्सु तेषु प्रतिभूपतीनलं विनिद्ररोमाजनि शृण्वति नलं। वस्तुतः सुन्दर एव अयं श्लोकः, सुन्दरमिदं पद्यं, संशयेव नास्ति। सा दमयन्ती पितुः आस्थानम् एत्य बन्दिनाम् अवसरेषु दत्तकर्णा तेषु प्रतिभूपतीन् पठत्सु, प्रतिभूपतीन् स्तुवत्सु, विनिद्ररोमा नलं शृण्वति अजनी इति अतीव सुन्दरतया श्रीहर्षः इमं विषयं प्रतिपादयति। किन्तु जगन्नाथः तत् पद्यं स्वीकृत्य अयि भोः श्रेष्ठकवे, त्वया एतावदपि न ज्ञातं वा? एकत्र सावसरेषु बन्दिनाम् इति षष्ठ्यन्ततया सः शब्दः दत्तः। पुनरपि पठत्सु तेषु प्रतिभूपतीनलम् इति सप्तम्यन्ततया निवेशः कृतः। जगन्नाथः वदति, एवम् एकस्मिन्नेव श्लोके एकस्य शब्दस्य एकत्र षष्ठ्यन्ततया अन्यत्र सप्तम्यन्ततया च प्रयोगेन विसंस्थूलत्वं जायते। क्रमेलकवत् इति वदति। क्रमेलकः यथा चलनं करोति विकटरूपेण हास्यास्पदरूपेण तथा भवति। तस्मात् किं कर्तव्यम्? उपासनार्थं पितुरागतापि सा दिने दिने सावसरेषु बन्दिनाम् इति षष्ठ्यन्तमेव अवशेष्य तस्य परिवर्तनम् अकृत्वा श्लोकं रचयति। एवम् इदानीं तु ललिताङ्ग्याः ललनायाः चलनमिव अतीव आकर्षकं भवति इति दर्शयति। इयमेव प्रतिभा जगन्नाथस्य, अन्यत्र एतादृशी प्रतिभा न दृश्यते। अतः अस्य जगन्नाथस्य ध्वनेर्विषये वा रसस्य विषये वा निष्कृष्टानि दर्शनानि वर्तन्ते। वाक्यं रसात्मकं काव्यम् इति विश्वनाथस्य काव्यलक्षणं सः खण्डयति। यदि एवं स्यात् तर्हि कपिबालविरसितानि महाकविभिः वर्णितानि काव्यत्वं न प्रपद्येरन् इति आक्षेपं करोति। पश्यन्तु भवन्तः, राघव विरह ज्वाला संतापित सख्य शैल शिखरेषु शिशिरे सुखं शयानाः कपयः कुप्यन्ति पवनतनयाय इति अनेनैव कश्चन श्लोकः रचितः। तत्र कपयः
ರಾಘವಸ್ಯ ವಿರಹ ಜ್ವಾಲಯ ಸಂತಾಪಿತ ಸಹ್ಯ ಶೈಲ ಶಿಖರೇಶು ಸುಖಂ ನ್ಯವಸನ್. ಹನುಮಾನ್ ಸೀತಾಯಾಃ ವಾರ್ತಾಂ ಪ್ರಾಪಯ್ಯ ರಾಘವಸ್ಯ ರಾಮಸ್ಯ ವಿರಹ ಜ್ವಾಲಾಂ ಶಾಂತಾಂ ಕೃತವಾನ್. ಅತಃ ಇದಾನೀಂ ಅಸ್ಮಾಕಂ ಶೀತಂ ಜಾಯತೆ ಇತಿ ಕಪಯಃ ಆಂಜನೇಯಾಯ ಕುಪ್ಯಂತಿ ಇತ್ಯುಕ್ತ್ವಾ ಚಮತ್ಕಾರಂ ಜನಯತಿ ಅಯಂ ಕವಿಃ. ಏತಾದೃಶೇಷು ಸ್ಥಳೇಷು ಅಪಿ ಕಾವ್ಯತ್ವಂ ಅಂಗೀಕಾರ್ಯಂ. ಕವಯಃ ಕಸ್ಯಚನ ವೃಕ್ಷಸ್ಯ ಶಾಖಾಃ ಕಥಂ ಚಲಂತಿ ಇತ್ಯಪಿ ವರ್ಣಯತಿ. ಕವಯಃ ವರ್ಣಯಂತಿ. ಯದಿ ರಸಾತ್ಮಕಮೇವ ವಾಕ್ಯಂ ಕಾವ್ಯಮಿತಿ ಕಥ್ಯತೆ ತದಾನೀಂ ತೇಷಾಂ ಕಾವ್ಯತ್ವಮೇವ ನ ಸ್ಯಾತ್ ಇತಿ ಆಕ್ಷೇಪಂ ದದಾತಿ. ಏವಂ ಭಾವಸ್ಯ ಭಾವಧ್ವನೇಃ ಭಾವಾಭಾಸಸ್ಯ ಸರ್ವೇಷಾಮಪಿ ಪ್ರಕಾರಾಣಾಂ ನಿರೂಪಣಂ ಅನೇನ ಜಗನ್ನಾಥೇನ ಕೃತಂ. ಗಂಗಾಯಾಂ ತಸ್ಯ ಮಹತೀ ಭಕ್ತಿಃ ಇತಿ ಅವೋಚಂ. ಅತ ಏವ ಗಂಗಾಲಹರಿ ತೇನ ವಿರಚಿತಾ. ಗಂಗಾಲಹರ್ಯಾಃ ಏಕೈಕಮಪಿ ಪದ್ಯಂ ರತ್ನಾಯತೆ ಅಮೃತವತ್ ಭವತಿ. ಏಕೈಕಮಪಿ ಪದ್ಯಂ. ಪುರೋಧಾವಂ ಧಾವಂ ದ್ರವಿಣಮಧಿರಾಘೂರ್ಣಿತದೃಶಾಂ ಮಹೀಪಾನಾಂ ನಾನಾತರುಣತರಖೇದಸ್ಯ ನಿಯತಂ ಮಮೈವಾಯಂ ಮಂತುಃ ಸ್ವಹಿತಶತಹಂತುಃ ಜಡಧಿಯಃ ಇತಿ ಸ್ವಸ್ಮಿನ್ನೇವ ದೋಷಂ ಸಹ ಆರೋಪಯತಿ. ಸಮುತ್ಪತ್ತಿ ಪದ್ಮಾ ರಮಣ ಪದ ಪದ್ಮಾವಲನಖಾತ್ ನಿವಾಸ ಕಂದರ್ಪ ಪ್ರತಿಭಟ ಜಟಾಜೂಟ ಭವನೆ ಅಥಾಯಂ ವ್ಯಾಸಂಗಃ ಹತಪತಿತ ನಿಸ್ತಾರಣ ವಿಧೌ ನ ಕಸ್ಮಾದುತ್ಕರ್ಷಃ ತವ ಜನನಿ ಜಾಯೇತ ಜಗತಿ. ಗಂಗಾ ನೂನಂ ಏತಾದೃಶಾನಿ ಪದ್ಯಾನಿ ಶ್ರುತ್ವಾ ಸಂತುತೋಷ ಇತ್ಯತ್ರ ನೈವ ಸಂಶಯಃ. ಸಮುತ್ಪತ್ತಿ ಪದ್ಮಾರಮಣ ಪದ ಪದ್ಮಾವಲನಖಾತ್ ನಿವಾಸಃ ಕಂದರ್ಪ ಪ್ರತಿಭಟಸ್ಯ ಶಿವಸ್ಯ ಜಟಾಜೂಟ ಸರಣೌ. ಇದಾನಿಂ ವ್ಯಾಸಂಗಃ ಅಭ್ಯಾಸಃ ಕುತ್ರ? ಹತಪತಿತ ನಿಸ್ತಾರಣ ವಿಧೌ. ಹೇ ಮಾತಃ ನ ಕಸ್ಮಾದ್ ಉತ್ಕರ್ಷಃ ತವ ಜನನಿ ಜಾಯೇತ ಜಗತಿ. ಸರ್ವಾಣಿ ಕಾರಣಾನಿ ವರ್ತಂತೆ. ಲೋಕೆ ಯಾನಿ ಯಾನಿ ಕಾರಣಾನಿ ಉತ್ಕರ್ಷಸ್ಯ ಭವಂತಿ ತಾನಿ ಸರ್ವಾಣ್ಯಪಿ ತ್ವಯಿ ವರ್ತಂತೆ ಇತ್ಯೇವ ಅಭಿಪ್ರೈತಿ. ತಸ್ಮಾತ್ ಏತಾದೃಶಸ್ಯ ಮಹಾಕವೇಃ ಜಗನ್ನಾಥಸ್ಯ ಏಕೈಕಮಪಿ ಪದ್ಯಂ ಆಸ್ವಾದ್ಯಂ ಸಹೃದಯೈಃ. ಏಕಃ ವಿಷಯಃ ಅತ್ರ ವಕ್ತವ್ಯಃ. ಕಾಳಿದಾಸಸ್ಯೇವ ಜಗನ್ನಾಥಸ್ಯ ವಿನಯಃ ನಾಸೀತ್. ಅಹಂ ಕೀದೃಶಃ ಕವಿಃ ಮದೀಯಂ ವಚಃ ಮಧುರತಮಂ ಇತಿ ಸಹ ಸಮ್ಯಕ್ ಜಾನಾತಿ ಸ್ಮ. ಅತಃ ತಸ್ಯ ವಾಕ್ಷು ಕದಾಚಿತ್ ಅಹಂಕಾರ ಸ್ಪರ್ಶಮಪಿ ಪಶ್ಯಾಮಃ. ಏಕತ್ರ ವದತಿ ಆಮೂಲಾದ್ರತ್ನಸಾನೋ ಮಲಯ ವಲಯಿತಾತ್ ಆಚಕೂಲಾತ್ ಪಯೋಧೇ ಯಾವಂತಃ ಸಂತಿ ಕಾವ್ಯ ಪ್ರಣಯನ ಪಟವಃ ತೇ
ವಿಶಂಕಂ ವದಂತು ಮೃದ್ವೀಕಾ ಮಧ್ಯ ನಿರ್ಯನ್ ಮುಸೃಣ ರಸಜರಿ ಮಾಧುರಿ ಭಾಗ್ಯ ಭಾಜಾಂ ವಾಚಾಂ ಆಚಾರ್ಯತಾಯಾಃ ಪದಮನುಭವಿತುಂ ಕೋಸ್ತಿ ಧನ್ಯೋ ಮದನ್ಯಃ ಇತಿ. ಆಮೂಲಾದ್ ರತ್ನಸಾನೋಃ ಮೇರುಪರ್ವತಃ ತಸ್ಮಾತ್ ಸ್ಥಳಾದಾರಭ್ಯ ಮಲಯ ವಲಯಿತಾತ್ ಆಚಕೂಲಾತ್ ಪಯೋಧೇ ದಕ್ಷಿಣಸ್ಯಾಂ ದಿಶಿ ಯಹ ಮಹೋದಧಿಃ ತಸ್ಯ ಕೂಲಾತ್ ಸಮಗ್ರೇಪಿ ದೇಶೆ ಯಾವಂತಃ ಸಂತಿ ಕಾವ್ಯ ಪ್ರಣಯನ ಪಟವಃ ತೇ ವಿಶಂಕಂ ವದಂತು ಮೃದ್ವೀಕಾ ಮಧ್ಯ ನಿರ್ಯನ್ ಮುಸೃಣ ರಸಜರಿ ಮಾಧುರಿ ಭಾಗ್ಯ ಭಾಜಾಂ ವಾಚಾಂ ಆಚಾರ್ಯತಾಯ ಪದಮನುಭವಿತುಂ ಕೋಸ್ತಿ ಧನ್ಯೋ ಮದನ್ಯಃ. ಅಹಮೇವ ತಾದೃಶಂ ಆಚಾರ್ಯ ಪದಂ ಅಲಂಕರ್ತುಂ ಶಕ್ತಃ इति सः वदति. एतादृशः अहङ्कारः कालिदासेन दृश्यते. मन्दः कवियश प्रार्थी गमिष्याम्यपास्यतां प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः इति विनयं दर्शयति कालिदासः. किन्तु जगन्नाथः एवं स्व अहङ्कारमपि प्रदर्शयति. मधुद्राक्षा साक्षात् अमृतम् अथ वामाधर सुधा कदाचित् केषाञ्चित् न खलु विदधीरन्नपि मुदं ध्रुवं ते जीवन्तोऽप्यहः मृतका मन्दमतयः न येषामानन्दं जनयति जगन्नाथ फणितिः. लोके अन्यः कः कविः एवमुक्तवान् वदन्तु. न क्वापि कवीनाम् एतादृशः गर्वः दृश्यते. मधु द्राक्ष साक्षात् अमृतम् अथ वामाधरसुधा कदाचित् केषाञ्चित् न खलु विदधीरन्नपि मुदं ध्रुवन्ते जीवन्तोऽपि अहः मृतकाः मन्दमतयः न येषाम् आनन्दं जनयति जगन्नाथ फणितिः. अतः अस्मिन् जगन्नाथे कश्चन दोषः उच्यते चेत् सः कः इति चेत् स्वल्पः गर्वः. विद्वत्वस्य प्राप्त्या तादृशः गर्वः आसीत्. एवं सः व्याकरणशास्त्रेपि कृतभूरिपरिश्रमः तत्रापि एकं ग्रन्थं रचयामास. भट्टोजिदीक्षितेन सिद्धान्तकौमुदीं रचयित्वा तदनन्तरं तस्याः व्याख्या प्रौढमनोरमाख्या स्वयं व्यरचि. सर्वे जानन्ति. किन्तु भट्टोजिदीक्षिताय अयं जगन्नाथः कुप्यते स्म. गुरुद्रोही भट्टोजिदीक्षितः इति जगन्नाथस्य अभिप्रायः. अतः प्रौढमनोरमां खण्डयितुं जगन्नाथः कुचवर्धिनीति नाम्ना व्याख्यानं कृतवान्. स्यति गर्वं गुरुद्रोहाम् इत्येव सः आरभते. एतादृशः विचारः अन्यत्र क्व लभ्यते जगन्नाथं परिहाय. अस्य जगन्नाथस्य विशेषः एतादृशः. किन्तु दुःखस्य अयं विषयः यत् तस्य सर्वे ग्रन्थाः न उपलभ्यन्ते. यमुनागद्यं तेन विरचितं यदि लभ्यम् अभविष्यत् तर्हि संस्कृताभिमानिनां सुकृतम्
अफलिष्यत् तस्य द्वित्राणि वाक्यान्येव रसगंगाधरे उपलभ्यन्ते। एतादृशः प्रतिभाशाली जगन्नाथः महाकाव्यमेकं किमर्थं न रचयामास? एकं नाटकं यदि तेन रचितं स्यात् तर्हि नूनं तस्य प्रतिभायाः उत्कर्षः अधिकः अस्माभिः ज्ञायेत। चंपू प्रबंधं वा महाकाव्यं वा दृश्यकाव्यं वा जगन्नाथः न अरचयत् इति दुःखस्य विषयः। तेन रचितः विमर्शग्रन्थ एव काव्यवत् प्रतिभाति इति अन्यदेतत्। तथापि महाकाव्यं यदि तेन रचितम् अभविष्यत् तर्हि अतीव सुन्दरम् अभविष्यत् इति तु अस्माकम् अभिप्रायः वर्तते। 17 शतमाने उदितेन नानाराज्ञाम् आस्थानेषु प्रदर्शितप्रभावेण अनेन जगन्नाथेन स्वप्रतिभायाः अत्युत्तमानि उदाहरणानि रचितानि इति सन्तोष्टव्यम्। रसगंगाधरे यावन्ति पद्यानि उपलभ्यन्ते तावन्ति सर्वाण्यपि स्वयं रचितानि। निर्माय नूतनमुदाहरणानुरूपं काव्यं मयात्र रचितं न परस्य किंचित् किं सेव्यते सुमनसां मनसापि गन्धः कस्तूरिका जनन शक्ति भृता मृगेण इति सः रसगंगाधरस्य आदावेव ब्रवीति। अतः एतादृशः प्रतिभाशाली श्रेष्ठः कविः विमर्शकः अस्माकं देशे जातः। केषाञ्चित् राज्ञां स्तुतिमपि सः चकार। अतः तस्य ग्रन्थानाम् अध्ययनम् अद्यापि अनुवर्तते। रसगंगाधरस्य अध्ययनं विना अलङ्कारशास्त्रस्य अध्ययनं संपूर्णं न भवति इत्येव सर्वेषामपि आलङ्कारिकाणां निश्चयः वर्तते। अस्य श्रेष्ठस्य कवेः विषये कानिचित् वचांसि देवभाषया वक्तुम् अवकाशः अद्य लब्धः इति नितान्तं तुष्यामि। बहवः अपेक्षन्ते देशभाषायां वा आङ्ग्लभाषायां वा भाषणं क्रियतामिति। या देवभाषा आबाल्यात् अधीता तस्याः प्रकाशने तस्याः अन्यत्र प्रदाने अवकाश एव न लभ्यते इति अतितमां दुःखस्य विषयः। किन्तु भारतीय विद्याभवनेन अन्यदेशस्थितेनापि मया एते विषयाः स्वरभाषायां निरूपिताः इति भारतीय विद्याभवनस्य अनुग्रहं मन्वानः
ಅಹಂ ಇದಾನೀಂ ವಿರಮಾಮಿ. ನಮಃ ಸರ್ವೇಭ್ಯಃ.